निशुम्भशुम्भमर्दनीं प्रचण्डमुण्डखण्डिनीं वने रणे प्रकाशिनीं भजामि विन्ध्यवासिनीं त्रिशूलरत्नधारिणीं धराविघातहारिणीं गृहे गृहे निवासिनीं भजामि विन्ध्यवासिनीं दरिद्रदुःखहारिणीं सतां विभूतिकारिणीं वियोगशोकहारिणीं भजामि विन्ध्यवासिनीं दशसुलोललोचनां लतां सदा वरप्रदां कपालशूलधारिणीं भजामि विन्ध्यवासिनीं करे मुदा गदाधरां शिवां शिवप्रदायिनीं वरावरानां शुभां भजामि विन्ध्यवासिनीं ऋषीन्द्रजामिनप्रदां त्रिदास्यरूपधारिणीं जले स्थले निवासिनीं भजामि विन्ध्यवासिनीं विशिष्टसृष्टिकारिणीं विशालरूपधारिणीं महोदरां विशालिनीं भजामि विन्ध्यवासिनीं पुरन्दरादिसेवितां मुरादिवंशखण्डिनीं विशुद्धबुद्धिकारिणीं भजामि विन्ध्यवासिनीम् इति श्रीविन्ध्येश्वरी स्तोत्रं सम्पूर्णम्।